प्रतिजरति प्रतिजरति यज्ञेन यज्ञं प्रतिजरति यज्ञेन यज्ञेन यज्ञं वाचा वाचा यज्ञं यज्ञेन यज्ञेन यज्ञं वाचा वाचा यज्ञं यज्ञं वाचा वाचं वाचं वाचा यज्ञं यज्ञं वाचा वाचं वाचा वाचं वाचं वाचा वाचा वाचं ब्रह्मणा ब्रह्मणा वाचं वाचा वाचा वाचं ब्रह्मणा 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 वाचं वाचं ब्रह्मणा ब्रह्म ब्रह्म ब्रह्मणा वाचं वाचं ब्रह्मणा ब्रह्मा ब्रह्म ब्रह्म ब्रह्मणा ब्रह्मणा ब्रह्म सद ब्रह्म ब्रह्मणा ब्रह्मणा ब्रह्म सह ब्रह्म ब्रह्म स देवता देवता स ब्रह्म ब्रह्म स देवता देवता स देवताश्च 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 देवता देवताश्चैवैव च देवता देवतास्तेव यज्ञं यज्ञमेव च चैव यज्ञं यज्ञं यज्ञमेवैव यज्ञं च यज्ञमेवैव यज्ञं च यज्ञं यज्ञं च मध्यतो मध्यतश्च यज्ञं यज्ञं च मध्यतः मध्यतश्च मध्यतो व्यवसत्पदि व्यवसत्पदि मध्यतश्च मध्यतो व्यवसत्पदि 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 मध्यतो मध्यतो व्यवसत्पदि तस्य तस्य व्यवसत्पदि मध्यतो मध्यतो व्यवसत्पदि तस्य व्यवसत्पदि तस्य तस्य व्यवसत्पदि व्यवसत्पदि तस्य व्यवसत्पदि व्यवसत्पदि तस्य व्यवसत्पदीति अवसर्पदि जनकुतः नदस्य तस्य नकुतः नकुतश्चन जनकुतो नकुतश्चन जनकुतः कुतश्च लोभाव्याध उपाव्याधश्च नकुतः कुतश्च लोभाव्याधः व्याधस्तन जनोपाव्याधो भवति भवत्यमाव्याधस्तन जनोपाव्याधो भवति व्याधो भवति भवत्युपाव्याध उपाव्याधो भवति न भवत्युपाव्याध उपाव्याधो भवति न व्याध इत्युपाव्याधः भवति न भवति भवति नैनमेनन्न भवति भवति नैनं नैनमेनन्न नैनमभिचरन्नभिचरन्नेनन्न नैनमभिचरन्नभिचरन्नेनमेनमभिचरन् स्मृते स्मृते विचरन् अभिचरन् स्मृते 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 विचरन् अभिचरन् स्मृत आज्ञा वैष्णवमाज्ञा वैष्णवग्स्मृते विचरन् अभिचरन् स्मृत आज्ञा वैष्णवमिचरन् आज्ञा वैष्णवमाज्ञा वैष्णवग्स्मृते स्मृत आज्ञा वैष्णवमेकादशकपालमेकादशकपालमाज्ञा वैष्णवग्स्मृते स्मृत आज्ञा वैष्णवमेकादशकपालमाज्ञा वैष्णवमेकादशकपालमेकादशकपालमाज्ञा वैष्णवमाज्ञा वैष्णवमेकादशकपालन्यर्निरेकादशकपालमाज्ञा वैष्णवमाज्ञा वैष्णवमेकादशकपालन्यज्ञा वैष्णवनित्याज्ञा वैष्णवम् एकादशकपालन्यर्भवेत् निर्भवेद्यं भवेद्यं यज्ञो यज्ञोऽयं भवेद्यं यज्ञः यज्ञो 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 नो पदमेतु पदमेन्न यज्ञो यज्ञो नो पदमेतु पदमेतु पदमेन्न नो पदमेदग्निरग्निरु पदमेन्न नो पदमेदग्निः वाचं दधाति दधाति वाचं वाचं दधाति प्रवदिता प्रवदिता दधाति वाचं वाचं दधाति प्रवदिता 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 दधाति दधाति प्रवदिता वाचो वाचः प्रवदिता दधाति दधाति प्रवदिता वाचः वाचो वाचः प्रवदिता प्रवदिता वाचो भवति भवति वाचः प्रवदिता प्रवदिता वाचो भवति प्रवदिता भवत्यपन्नदति भवति वाचो वाचो भवत्यपन्नदति भवत्यपन्नदति भवति भवत्यपन्नदति भवति भवत्यपन्नदति भवति भवत्यपन्नदति भवति अपन्नदति भवति भवत्यपन्नदत्यपन्नदति भवति तस्मात् तस्मात् भवत्यपन्नदत्यपन्नदति भवति तस्मात् तस्मात् भवति भवति तस्मात् मनुष्या मनुष्यास्तस्मात् भवति भवति तस्मात् मनुष्याः मनुष्यास्तस्मात् तस्मात् मनुष्याः सर्वां सर्वां मनुष्याः
तस्मात् तस्मान् मनुष्याः सर्वागो सर्वान् मनुष्याः सर्वां वाचं वाचको सर्वां मनुष्याः सर्वां वाचं वाचको सर्वागो सर्वां वाचं वदन्ति वाचको सर्वागो सर्वां वाचं वदन्ति वाचं वदन्त्याग्नेयं वदन्ति वाचं वदन्त्याग्नेयं वदन्त्याग्नेयं कृष्णग्रीवं कृष्णग्रीवमाग्नेयं वदन्ति वदन्त्याग्नेयं कृष्णग्रीवमाग्नेयं कृष्णग्रीवं कृष्णग्रीवमाग्नेयं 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 कृष्णग्रीवमालभेदलभेता कृष्णग्रीवं कृष्णग्रीवमालभेदा कृष्णग्रीवमिति कृष्णग्रीवं मालभेदलभेदालभेद सौम्यगो सौम्यल्लभेदालभेद सौम्यं भेद सौम्यगो सौम्यल्लभेदलभेद सौम्यं बभ्रं बभ्रगो सौम्यल्लभेदलभेद सौम्यं बभ्रं बभ्रगो सौम्यगो सौम्यं बभ्रं जोगामयामि बभ्रगो सौम्यं बभ्रं जोगामयामि योगामयावे बभ्रं योगामयाव्यग्निमग्निं योगामयावे बभ्रं योगामयाव्यग्निं योगामयाव्यग्निं वै वा अग्निं योगामयाव्यग्निं वै योगामयावे अग्निं वै वा अग्निमग्निं वा एतस्यैतस्य वा अग्निमग्निं वा एतस्यैतस्य वै वा एतस्य शरीरको शरीरमेतस्य वै वा एतस्य शरीरम् एतस्य शरीरको शरीरमेतस्यैतस्य शरीरं गच्छति शरीरमेतस्यैतस्य शरीरं गच्छति शरीरको शरीरं गच्छति सोमको सोमं गच्छति शरीरको शरीरं गच्छति सोमं सोमको सोमं गच्छति सोमको रसो रसः सोमं गच्छति सोमको रसः सोमको रसो यस्य रसः सोमको रसो यस्य रसो यस्य ज्योग्यस्य रसो यस्य ज्योग्यस्य यस्य ज्योगामयत्यामयति ज्योग्यस्य यस्य ज्योगामयति ज्योगामयत्यग्नेरग्नेरामयति शरीरको शरीरमस्यैवैवास्तु शरीरमस्यास्तु शरीरं निष्क्रीणाति शरीरमस्यास्तु शरीरं निष्क्रीणाति शरीरको शरीरं निष्क्रीणाति सोमात् निष्क्रीणाति शरीरको शरीरं निष्क्रीणाति सोमात् निष्क्रीणाति सोमात् रसको सोमात् निष्क्रीणाति सोमात् रसं क्रीणाधीति क्रीणाधि सोमात् रसको सोमात् रसमुतो सोमात् रसमुत यदि यद्युतरसको रसमुदयति यदीतासुर्यदीतासुर्भवति भवतीतासुर्भवति भवति जीवत्येवैव जीवत्येव सौम्यगो सौम्यमेव जीवत्येव सौम्यमेव सौम्यं बभ्रगो सौम्यमेवैव सौम्यं बभ्रगो सौम्यगो सौम्यं बभ्रगो सौम्यगो सौम्यं बभ्रमालभेदा कृष्णग्रीवं
आग्नेयं लभेदलभेदाग्नेयं कृष्णग्रीवम् आग्नेयं कृष्णग्रीवं कृष्णग्रीवमाग्नेयमाग्नेयं कृष्णग्रीवं प्रजाकामः प्रजाकामः कृष्णग्रीवमाग्नेयमाग्नेयं कृष्णग्रीवं प्रजाकामः कृष्णग्रीवं प्रजाकामः प्रजाकामः कृष्णग्रीवं कृष्णग्रीवं प्रजाकामः सोमः सोमः प्रजाकामः कृष्णग्रीवं कृष्णग्रीवं प्रजाकामः सोमः कृष्णग्रीवमिति कृष्णग्रीवं प्रजाकामः सोमः सोमः प्रजाकामः प्रजाकामः सोमो वै वै सोमः प्रजाकामः प्रजाकामः सोमो वै प्रजाकामः प्रजाकामः सोमो वै वै सोमः सोमो वै रेतो धा वै सोमः सोमो वै रेतो धा प्रजागुं सोमारोद्रगुं सोमारोद्रं प्रजां प्रजागुं सोमारोद्रं चरं चरगुं सोमारोद्रं प्रजागुं सोमारोद्रं चरं प्रजामिति सोमारोद्रं चरं चरगुं सोमारोद्रगुं सोमारोद्रं चरुण्यरुणिश्चरगुं सोमारोद्रगुं सोमारोद्रं चरुण्यः सोमारोद्रमिति सोमारोद्रं चरुण्यर्निश्चरं चरुण्यर्भवेत् भवेन्निश्चरं चरुण्यर्भवेत् सौम्य सौम्यो सौम्य सौम्योभिचरन् सौम्यो वै वै सौम्योभिचरन् सौम्यो वै सौम्यो वै वै सौम्य सौम्यो वै देवतया देवतया वै सौम्य सौम्यो वै देवतया देवतया वै वै देवतया पुरुषः पुरुषो देवतया वै वै देवतया पुरुषः देवतया पुरुषः पुरुषो देवतया देवतया पुरुष एष एष पुरुषो देवतया देवतया पुरुष एषः एष पुरुषः पुरुष एष रुद्रो रुद्र एष पुरुषः पुरुष एष रुद्रः एष रुद्रो रुद्र एष एष रुद्रो यद्यद्रुद्र एष एष रुद्रो यद् रुद्रो रुद्रो यदग्निरग्निर्यद्रुद्रो रुद्रो यदग्निः अग्निरग्निर्यद्यदग्निः स्वाया स्वाया अग्निर्यद्यदग्निः स्वाया स्वाया अग्निरग्निस्वाया एवैव स्वाया अग्निरग्निस्वाया एव स्वाया एवैव स्वाया स्वाया एवैनमेनमेव स्वाया स्वाया एवैनमेवैवैनं देवतायै देवताया एनमेवैवैनं देवतायै एनं देवतायै देवताया एनमेनं देवतायै निष्क्रिय निष्क्रिय देवताया एनमेनं देवतायै निष्क्रिय देवतायै निष्क्रिय निष्क्रिय देवतायै देवतायै निष्क्रिय रुद्राय रुद्राय निष्क्रिय देवतायै देवतायै निष्क्रिय रुद्राय निष्क्रिय रुद्राय रुद्राय निष्क्रिय निष्क्रिय रुद्रायाप्यपि रुद्राय निष्क्रिय निष्क्रिय रुद्रायापि रुद्रायाप्यपि रुद्राय रुद्रायापि दधाति दधात्यपि रुद्राय रुद्रायापि दधाति दधाति दधात्यप्यपि दधाति ताजक ताजक दधात्यप्यपि दधाति ताजक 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 दधाति दधाति ताजकार्तिमार्तिं ताजक दधाति दधाति ताजकार्तिं ताजकार्तिमार्तिं ताजक ताजकार्तिमार्तिं ताजक ताजकार्तिमार्तिमार्तिमार्तिमार्च्छत्युच्छत्यार्तिमार्तिमार्च्छति आच्छत्युच्छत्यार्च्छति सोमारोद्रं सोमारोद्रमृच्छत्यार्च्छति सोमारोद्रं छति सोमारोद्रगं सोमारोद्रमुच्छत्युच्छति सोमारोद्रं चरं चरगं सोमारोद्रमुच्छत्युच्छति सोमारोद्रं चरं सोमारोद्रं चरं चरगं सोमारोद्रगं सोमारोद्रं चरुण्यरुणिश्चरगं सोमारोद्रगं सोमारोद्रं चरुण्यः सोमारोद्रमिति सोमारोद्रं चरुण्यरुणिश्चरं चरुण्यर्भवेत् भवेन्निश्चरं चरुण्यर्भवेत् योगामयाभि योगामयाभि भवेन्निर्निर्भवेत् योगामयाभि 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 भवेत् भवेत् योगामयाभि सोमकं सोमं योगामयाभि भवेत् भवेत् योगामयाभि सोमं योगामयाभि सोमकं सोमं योगामयाभि योगामयाभि सोमं वै वै सोमं योगामयाभि योगामयाभि सोमं वै योगामयाभि दिज्योगामयाभि सोमं वै वै सोमकं सोमं वा एतस्यैतस्य वै सोमकं सोमं वा एतस्यैतस्य वै वा एतस्य रसोरस एतस्य वै वा एतस्य रसः एतस्य रसोरस एतस्यैतस्य
एतस्य रसो गच्छति गच्छति रस एतस्यैतस्य रसो गच्छति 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 रसो रसो गच्छत्यग्निमग्निं गच्छति रसो रसो गच्छत्यग्निं गच्छत्यग्निमग्निं गच्छति गच्छत्यग्निगो शरीरगो शरीरमग्निं गच्छति गच्छत्यग्निगो शरीरमग्निगो शरीरगो शरीरमग्निमग्निगो शरीरय्यस्य यस्य शरीरमग्निमग्निगो शरीरय्यस्य शरीरय्यस्य यस्य शरीरगो शरीरय्यस्य ध्योग्यस्य शरीरगो शरीरय्यस्य ध्योग्यस्य ध्योग्यस्य ध्योगामयत्यामयति ध्योग्यस्य ध्योगामयति ध्योगामयत्यामयति ध्योगामयति सोमात् सोमादामयति ध्योगामयति सोमादामयति सोमात् सोमादामयत्यामयति सोमादेवैव सोमादामयत्यामयति सोमादेवा सोमादेवैव सोमात् सोमादेवास्यास्यैव सोमात् सोमादेवास्य निष्क्रीणाति निष्क्रीणाति रसमस्यास्य रसं निष्क्रीणाति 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 रसगो रसं निष्क्रीणात्यग्नेरग्नेर्निष्क्रीणाति रसगो रसं निष्क्रीणात्यग्नेरग्नेर्निष्क्रीणाति निष्क्रीणात्यग्नेः शरीरगो शरीरमग्नेर्निष्क्रीणाति निष्क्रीणात्यग्नेः शरीरं क्रीणाति शरीरगो शरीरमग्नेरग्नेः शरीरमुदात शरीरमग्नेरग्नेः शरीरमुदात शरीरगो शरीरमुदयति यद्युत शरीरगो शरीरमुदयति यद्युतोदयति तासु यद्युतोदयति तासु भवति भवति तासुर्यदिगदितासुर्भवति एव भवति भवत्येवैव भवत्यग्नये भवत्येवैव भवत्यग्नये भवति भवत्यग्नयेन्न पदयेग्नये भवति भवत्यग्नयेन्न पदयेग्नयेन्न पदये पुरोडाशं पुरोडाशमन्न पदयेग्नयेग्नयेन्न पदये पुरोडाशं पदये पुरोडाशं पुरोडाशमन्न पदयेन्न पदये पुरोडाशमष्टाकबालमष्टाकबालं पुरोडाशमन्न पदयेन्न पदये पुरोडाशमष्टाकबालम् अन्नपदयेत्यन्नापदये पुरोडाशमष्टाकबालमष्टाकबालं पुरोडाशं पुरोडोऽसुमष्टाकबालं जन्निरष्टाकबालं पुरोडाशं पुरोडाशमष्टाकबालन्निरष्टाकबालमष्टाकबालं निर्ममेत्तवेन्निरष्टाकबालमष्टाकबालं निर्ममेत्तवेन्निरष्टाकबालं निर्ममेत्तवेन्निर्निर्ममेद्यो योपवेन्निर्निर्ममेद्यः कामयेत कामयेत योपवेत्तवेद्यः कामयेत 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 यो यः कामयेतान्नपतिरन्नपतिः कामयेत यो यः कामयेतान्नपतिः कामयेतान्नपतिरन्नपतिः कामयेत कामयेतान्नपतिः स्यागस्यामन्नपतिः कामयेत कामयेतान्नपतिः स्यागस्यामन्नपतिरन्नपतिः स्याविदेति स्यामन्नपतिरन्नपतिः स्याविति स्यागस्यामित्यग्निमग्निविति स्वेन भागधेयेन भागधेयेन स्वेनान्नपतिमन्नपतिग्स्वेन भागधेयेन स्वेन भागधेयेन भागधेयेन स्वेन भागधेयेनोपभागधेयेन स्वेन भागधेयेनोपभागधेयेन भागधेयेनोपधावति धावन्त्यो भागधेयेन भागधेयेनोपधावति भागधेयेनेति भागाधेयेन धावति धावत्योपधावति सतधावत्योपधावति धावति धावति स एवैव सधावति धावति स एवैव सत एवैनमेव सत एवैनमेनमेवैनमन्नपतिमन्नपतिमेनमेवैनमन्नपतिं करोति करोत्यन्नपतिमेनमेनमन्नपतिं करोति करोत्यन्नपतिमन्नपतिं करोत्यन्नपतिरन्नपतिः करोत्यन्नपतिमन्नपतिं करोत्यन्नपतिः करोत्यन्नपतिरन्नपतिः करोति करोत्यन्नपतिरेवैवान्नपतिः करोति करोत्यन्नपतिरेव
भवति भवत्येवान्नपतिरन्नपतिरेव भवति एव भवति भवत्येवैव भवत्यग्नये भवत्येवैव भवत्यग्नये भवति भवत्यग्नये पवमानाय पवमानायाग्नये भवति भवत्यग्नये पवमानाय पवमानायाग्नये पवमानाय पुरोडाशं पुरोडाशं पवमानायाग्नये पवमानाय पुरोडाशं पवमानाय पुरोडाशं पुरोडाशं पवमानाय पवमानाय पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशं पवमानाय पवमानाय पुरोडाशमष्टाकपालं पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालं निर्निरष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालं अष्टाकपालं निर्निरष्टाकपालमष्टाकपालं निर्वपेत्वपेन्निरष्टाकपालमष्टाकपालं निर्वपेत्ताकपालमित्यष्टाकपालं निर्वपेत्वपेन्निर्निर्वपेदग्नयेग्नये वपेन्निर्निर्वपेदग्नये भवेत्वपेदग्नये पावकाय पावकायाग्नये भवेत्वपेदग्नये पावकाय पावकाय पावकायाग्नयेग्नये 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 पावकायाग्नये पावकायाग्नयेग्नये पावकाय पावकायाग्नये शुचये शुचयेग्नये पावकाय पावकायाग्नये शुचये शुचये शुचयेग्नयेग्नये शुचये ज्योगामयामि ज्योगामयामि शुचयेग्नयेग्नये शुचये ज्योगामयामि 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 शुचये शुचये ज्योगामयामि यद्यद्योगामयामि शुचये शुचये ज्योगामयामि यत् योगामयामि यद्यद्योगामयामि योगामयामि यदग्नयेग्नये यद्योगामयामि योगामयामि यदग्नये योगामयामि दिग्योगामयामि यद्यग्नये यद्यग्नये पवमानाय पवमानायाग्नये यद्यग्नये पवमानाय पवमानाय पवमानायाग्नये पवमानाय निर्भवति निर्भवति पवमानायाग्नये पवमानाय निर्भवति पवमानाय निर्भवति निर्भवति पवमानाय पवमानाय निर्भवति प्राणं प्राणं निर्भवति पवमानाय पवमानाय निर्भवति प्राणं निर्भवति प्राणं प्राणं निर्भवति निर्भवति प्राणमेवैव प्राणं निर्भवति निर्भवति प्राणमेव निर्भवतीतिः प्राणमेवैव प्राणं प्राणमेवास्मिन् अस्मिन्नेव प्राणं प्राणमेवास्मिन् प्राणमिति प्राणम् एवास्मिन् अस्मिन्नेवैवास्मिन् तेन तेनास्मिन्नेवैवास्मिन् तेनास्मिन् तेन तेनास्मिन्नस्मिन् तेन दधाति दधाति तेनास्मिन्नस्मिन् तेन दधाति तेन दधाति दधाति तेन तेन दधाति यद्यद्दधाति तेन तेन दधाति यद्यद्दधाति दधाति यदग्नयेग्नये यद्दधाति दधाति यदग्नये यदग्नयेग्नये यद्यदग्नये पावकाय पावकायाग्नये यद्यदग्नये पावकाय पावकाय पावकायाग्नयेग्नये पावकाय वाचं वाचं पावकायाग्नयेग्नये पावकाय वाचं कामतो पावक्रामतो यो यः क्रामतो पावक्रामतो यः क्रामतो यो नमलय्य क्रामतः क्रामतो योऽलं योऽलमलय्यो योऽलं प्रजायै प्रजाया अलय्यो योऽलं प्रजायै प्रजाया अलमलं प्रजायै सन् प्रजाया अलमलं प्रजायै सन् प्रजायै प्रजायै सन् प्रजां प्रजागो सन् प्रजायै प्रजायै सन् प्रजायै प्रजां प्रजागो सन् सन् प्रजां प्रजागो सन् सन् प्रजां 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 न विन्दते विन्दते न प्रजां प्रजां न विन्दते विन्दते न विन्दते वायुं वायुं विन्दते न विन्दते वायुं विन्दते वायुं वायुं विन्दते विन्दते वायुमेवैव वायुं विन्दते विन्दते वायुमेव वायुं वायुमेव शिवेन संनियुत्पन्नमेव वायुं वायुमेव नियुत्पन्नम् एव नियुत्पन्नम् नियुत्पन्नमेवैव नियुत्पन्नग्गस्वेन स्वेन नियुत्पन्नमेवैव नियुत्पन्नग्गस्वेन नियुत्पन्नग्गस्वेन स्वेन नियुत्पन्नम् नियुत्पन्नग्गस्वेन भागधेयेन भागधेयेन स्वेन नियुत्पन्नम् नियुत्पन्नग्गस्वेन भागधेयेन नियुत्पन्नम् भागधेयेन भागधेयेन स्वेन स्वेन भागधेयेन
भागधेयेन भागधेयेनोपधावति धावत्युपभागधेयेन भागधेयेनोपधावति सधावत्युपधावति धावति स एवैव सधावति धावति स एवैव तद एवास्मा एव तद एवास्मै अस्मादेवैवास्मै प्राणापानाभ्यामस्मा एवैवास्मै प्राणापानाभ्यामस्मास्मै प्राणापानाभ्याम् प्राणापानाभ्यामस्मास्मै प्राणापानाभ्याम् प्राणापानाभ्याम् प्रजाम् प्राणापानाभ्याम् प्राणापानाभ्याम् प्रजाम् प्राणापानाभ्याम् प्रजाम् प्राणापानाभ्यामिति प्राणापानाभ्याम् प्रजाम् प्रजनयति जनयति प्रजाम् प्रजनयति प्रजनयति विन्दते जनयति प्रजनयति विन्दते जनयति विन्दते प्रजाम् विन्दते जनयति विन्दते प्रजाम् विन्दते प्रजाम् वायवे प्रजाम् विन्दते प्रजाम् वायवे प्रजाम् वायवे नियुक्तते वायवे प्रजाम् वायवे नियुक्तते वायवे नियुक्तते वायवे नियुक्तत नियुक्तते वायवे नियुक्तत नियुक्तत आलभेता नियुक्तत आलभेता ज्योगामयावी प्राणः प्राणो ज्योगामयावी ज्योगामयावी प्राणः प्राणः प्राणो ज्योगामयावी प्राणो वै प्राणो ज्योगामयावी प्राणो वै ज्योगामयावी आमयावी वै प्राणः प्राणो वै वायुर्वै प्राणः प्राणो वै वायुः वायुर्वै वायुरपानो वायुर्वै वायुरपानः वायुर्पानो नियन्तेरपानो वायुर्पानो नियतपानो नियत्प्राणापानो नियतपानो नियत्प्राणापानो प्राणापानो नियत्प्राणापानो खलु प्राणापानो नियत्प्राणापानो खलु प्राणापानो खलु वै खलु प्राणापानो खलु वै प्राणापानो वै खलु वा एतस्मात् वै खलु वा एतस्मात् वै वा एतस्मात् वै वा क्रामतो वै तस्मादेतस्मादपक्रामतः भावक्रामतो यस्य क्रामतो भावक्रामतो यस्य क्रामतो यस्य ज्योग्यस्य क्रामतः क्रामतो यस्य ज्योग्यस्य ज्योगामयत्यामयति ज्योग्यस्य यस्य ज्योगामयति ज्योगामयति वायुमामयति ज्योगामयति वायुमामयत्यामयति वायुमेवैव वायुमामयत्यामयति वायुमेव वायुमेव नियुत्पन्तमेव वायुमेव नियुत्पन्तमेवैव नियुत्पन्तग्रस्वेन नियुत्पन्तमेवैव नियुत्पन्तग्रस्वेन नियुत्पन्तग्रस्वेन भागधेयेन स्वेन नियुत्पन्तग्रस्वेन भागधेयेन नियुत्पन्तमिति नियुत्पन्तस्वेन भागधेयेन स्वेन भागधेयेन
भागधेयेन स्वेन भागधेयेनोपभागधेयेन भागधेयेनोपधावति धावत्युपभागधेयेन भागधेयेनोपधावति धावति धावत्युपधावति सधावत्युपधावति संधो संधो चौषधेना मोषधेनाञ्च संधो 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 जल संधावा संधो जल संधावा संधावा संधो संधावा लभते लभता संधो संधावा लभते उभयस्य लभता लभत उभयस्य लभते लभत उभयस्यावरुद्ध्या अवरुद्ध्या उभयस्य लभते लभत उभयस्यावरुद्ध्या उभयस्यावरुद्ध्यै विशाखो वरुद्ध्या उभयस्यावरुद्ध्यै विशाखो वरुद्ध्या अवरुद्ध्यै विशाखो योपो विशाखो वरुद्ध्या अवरुद्ध्यै विशाखो योपः विशाखो योपो विशाखो योपो भवति योपो विशाखो योपो भवति भवति योपो भवति द्वे भवति योपो भवति द्वे भवति द्वे भवति द्वे देवते समृद्धि देवते समृद्धि देवते समृद्धि मैत्रको समृद्धि देवते समृद्धि मैत्रम् मैत्रको समृद्धि मैत्रश्वेतम् मैत्रको समृद्धि मैत्रश्वेतम् श्वेतम् मैत्रम् मैत्रश्वेतमाश्वेतम् कृष्णं वारुणं कृष्णं वारुणं कृष्णं योगामयावि कृष्णं वारुणं कृष्णं योगामयावि कृष्णं योगामयावि योगामयावि कृष्णं योगामयावि योगामयावि यन्मैत्रो यज्योगामयावि यन्मैत्रः योगामयावि यन्मैत्रो यद्यन्मैत्रो भवति मैत्रो यद्यन्मैत्रो भवति मैत्रो भवति मित्रेण भवति मैत्रो भवति मित्रेण भवति मित्रेणैव मित्रेण भवति मित्रेणैव स्मा एव मित्रेण मित्रेणैवास्मै वर्णमस्मा एवैवास्मै वर्णमस्मास्मै वर्णगो शमयति वर्णमस्मात्मै वर्णगो शमयति वर्णगो शमयति यद्यच्छमयति वर्णगो शमयति यद्यच्छमयति यद्वारुणो यच्छमयति यद्वारुणः यद्वारुणः साक्षात् वारुणो यद्वारुणः साक्षात् वारुणः साक्षादेवैव साक्षात् वारुणो वारुणः साक्षादेव साक्षादेवैनम् साक्षादेवैनम् वर्णभाषादेनमेवैनम् वर्णभाषादेनमेनम् वर्णभाषान् मुञ्चति वर्णभाषादेनमेनम् वर्णभाषान् मुञ्चति वर्णभाषान् मुञ्चति वर्णभाषात् वर्णभाषान् मुञ्चति यतोऽमुञ्चति वर्णभाषात् वर्णभाषान् मुञ्चत्यता
प्रजागाम